Hare Krishna. We are learning Srimad Bhagavatam, important verses. We are now in the second canto. Let us learn 2.9.33 onwards today. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Aham eva Asam eva Agre Na Anyat Yat Sat Asat Param Paschat Aham Yat Etaccha Yaha Avashishyeta Saha Asmi Aham Aham Evasam Evagre Aham Evasam Evagre Nanyat Yat Sad Asat Param Paschad Aham Yat Etaccha Yovashishyeta Sosmyaham Aham Evasam Evagre Nanyat Yat Sad Asat Param Paschad Aham Yat Etaccha Yovashishyeta Sosmyaham Aham Evasam Evagre Nanyat Yat Sat Asat Param Paschad Aham Yat Etaccha Yovashishyeta Sosmyaham Aham eva Brahma, it is I, the personality of Godhead, who was existing before the creation. Then there was nothing but myself, nor was there the material nature, the cause of this creation. That which you see now is also I, the personality of Godhead. And after annihilation, what remains will also be I, the personality of Godhead. Aham yevasam yevagre Aham yevasam yevagre Nanyad yat sat asat param Nanyad yat sad asat param Paschad aham yadetaccha Paschad aham yadetaccha
पश्चादहं यद्येत यो वशिष्येत योऽसोऽस्म्यहम् यो वशिष्येत सोऽस्म्यहम् यो वशिष्येत सोऽस्म्यहम् यो अहं येवासं येवाग्रे नान्यद्यत् सदसत्परम् अहं येवाग्रे नान्यद्यत् सदसत्परम् अहं येवासमेवाग्रे नान्यत् सदसत्परम् अहं येवाग्रे नान्यद्यत् सदसत्परम् पश्चादहं यदेतच्च यो वसिष्येत सोऽस्म्यहम् पश्चादहं पश्चादहं यदेतच्च यो वसिष्येत सोऽस्म्यहम् यो वशिष्येत सोऽस्म्यहम् अहं येवासमेवाग्रे नान्यद्यत् सदसत्परम् पश्चादहं यदेतच्च यो वसिष्येत सोऽस्म्यहम् अहं येवाग्रे नान्यद्यत् सदसत्परम् अहं येवासमेवाग्रे नान्यद्यत् असत्परम् पश्चादहं यदेतच्च यो वसिष्येत सोऽस्म्यहम् अस्मि अहम्। अगला श्लोक 2.9.34 ऋते ऋते अर्थम अर्थम यत् प्रतीयेत न प्रतीयेत च आत्मनि तत् विद्यात् आत्मनः मायां यथा आभासः यथा तमः ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद् विद्यात् आत्मनः आंसर तद् विद्यात् आत्मनो मायां यथा भासो यथा तमः दो लाइन ऋतेर्थम यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात्
आत्मनो मायां यथा भासो यथा तमः तद्विद्या तद्विद्या आत्ममायां आत्ममायां भासो यथा भासो यथा तमः। पुरस्लो ऋतेर्थम यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः कृतार्थे कृतेर्थं यत् यत् प्रतीयेत प्रतीयेत चात्मनि प्रतीयेत चात्मनि तद्विद्या आत्मनो मायां तद्विद्यात् भासो यथा भासो यथा तमः। O Brahma, whatever appears to be of any value, if it is without relation to me, has no reality. Know it as my illusory energy, that reflection which appears to be in darkness. Ritertham yat pratiyeta कृतेर्थ कृतेर्थं यत् प्रतीयेत Rutertham yat pratiyeta कृतेर्थं कृतेर्थं यत् यत् प्रतीयेत प्रतीयेत न प्रतीयेत चात्मनि न प्रतीयेत चात्मनि चात्मनि न प्रतीयेत चात्मनि न प्रतीयेत प्रतीयेत तद्विद्यात् आत्मनो मायाम् तद्विद्यादात्मनो मायाम् तद्विद्यात् आत्मनो मायाम् तद्विद्यादात्मनो मायाम् यथा भासो यथा तमः यथा भासो यथा यथा भासो यथा तमः यथा भासो यथा ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि कृतेर्थं यत् प्रतीयेत ऋते एक मिनट में हरे कृष्णा हरे कृष्ण प्रभु। हरे कृष्णा हरे कृष्ण प्रभु जी। सुनाई दे रहे हरे कृष्णा प्रभु जी। Yes. अभी सुनाई दे रहा बीच प्रभु में जी, नहीं पहले सुनने को नहीं आता सुनाई था। नहीं दिया। एक ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि कृतेर्थं यत् चात्मनि तद्विद्याद् आत्मनो मायां यथा भासो यथा तमः तद्विद्यात्मनो तद्विद्याद् आत्मनो मायां यथा भासो यथा तमः ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्याद् आत्मनो मायां यथा भासो यथा तमः कृतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि भासो यथा तमः। ऋतेर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्याद् आत्मनो मायां
यथा भासो यथा तमः वेदं यत् प्रतीयेत न प्रतीयेत च मनो माया verse number 2.9.35 यथा महान्ति महान्ति भूतानि भूतानि भूतेषु भूतेषु उच्च उच्च अवचेषु अवचेषु अणु अणु प्रविष्टानि प्रविष्टानि अप्रविष्टानि अप्रविष्टानि तथा तथा तेषु न तेषु तेषु न तेषु अहम् अहम् यथा महान्ति भूतानि यथा महान्ति भूतानि भूतेषु भूतेषु चाश्वसेष्वनु ये सब जोड़कर है भूतेषु चावचेष्वनु भूतेषु चावशेष्वनु प्रविष्टान्यप्रविष्टानि प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् तथा तेषु न तेष्वहम् लाइन बाय लाइन यथा महान्ति भूतानि भूतेषु चावचेष्वनु यथा भूतेषु चावशेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् पूरा श्लोक यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् यथा महान्ति भूतानि भूतेषु चाश्वसेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् मीनिंग देखेंगे वो ब्रह्मा all this Krishna is talking to Brahma. Please know that the universal elements enter into the cosmos and at the same time do not enter into the cosmos. Similarly, I myself also exist within everything created and at the same time I am outside of everything. All these are also there in the 7th chapter of Bhagavad Gita. चलो सीखेंगे यथा महान्ति भूतानि यथा महान्ति भूतानि भूतेषु चावचेष्वनु भूतेषु चाश्वसेष्वनु प्रविष्टान्यप्रविष्टानि प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् तथा तेषु न तेष्वहम्
यथा महान्ति भूतानि भूतेषु चावचेष्वनु यथा महान्ति भूतानि यथा महान्ति भूतानि भूतेषु चाश्वचेष्वनु यथा महान्ति भूतानि प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् तेष्वहम् यथा महन्ति भूतानि भूतेषु चाश्वशेष्वनो प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् प्रविष्टानि तथा तेषु न तेष्वहम् यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टानि तथा तेषु न तेष्वहम् यथा महान्ति भूतानि भूतेषु चावचेष्वनो आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा 2.9.33, 34 and 35. अहं एवासं एवाग्रे नान्यदस्यत्सदसत्परं पश्चाद् अहं यदेतच्च योऽवशिष्येत सोऽस्म्यहम् 2.9.34. ऋतेर्तं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायां यथा भासो यथा तमः 2.9.35. यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्. Repeat after me. Hare Krishna, हरे कृष्ण हरे Krishna Krishna, Hare Hare, कृष्ण कृष्ण हरे हरे Hare Rama, Hare Rama, हरे राम हरे राम Rama Rama, Hare Hare. राम राम